बुद्धिस्तोत्र। याज्ञवल्क्य उवाच। कृपां कुरु जगन्मात मामेवं हततेजसं। गुरुशापात् स्मृतिभ्रष्टं विद्याहीनं च दुःखितं। ज्ञानं देहि स्मृतिं विद्यां शक्तिं शिष्यप्रबोधिनीं। ग्रन्थकर्तृत्वशक्तिं च सुशिष्यं सुप्रतिष्ठितं। प्रतिभां सत्सवायां च विचारक्षमतां शुभां। लुप्तं सर्वं दैवयोगान् नवीभूतं पुनः कुरु। यथाङ्कुरं भस्मनि च करोति देवता पुनः। ब्रह्मस्वरूपा परमा ज्योतिरूपा सनातनी। सर्वविद्यादिदेवी या तस्यै वाण्यै नमो नमः। विसर्गबिन्दुमात्रासु यदधिष्ठानमेव च तदधिष्ठात्रिया देवी तस्यै नित्यै नमो नमः। व्याख्यास्वरूपा सा देवी व्याख्याधिष्ठातृरूपिणी। यया विना प्रसंख्यावान् संख्यां कर्तुं न शक्यते। कालसंख्यारूपाया तस्यै देव्यै नमो नमः। ब्रह्मसिद्धान्तरूपाया तस्यै देव्यै नमो नमः। स्मृतिशक्ति ज्ञानशक्ति बुद्धिशक्ति स्वरूपिणी। प्रतिभा कल्पना शक्तिर्या च तस्यै नमो नमः। सनत्कुमारो ब्रह्माणं ज्ञानं पप्रच्छ यत्र वै। बभूवमूकवत्सोऽपि सिद्धान्तं कर्तुमक्षमः। तदा जगाम भगवान् आत्मा श्रीकृष्ण ईश्वरः। उवाच सचतां स्तौहि वाणीम् इष्टां प्रजापते। स चतुष्टावतां ब्रह्म चाज्ञया परमात्मनः। चकार तत्प्रसादेन तदा सिद्धान्तमुत्तमं। यदापि अनन्तं पप्रच्छ ज्ञानम् एकं वसुन्धरा। बभूवमूकवत्सोऽपि सिद्धान्तं कर्तुमक्षमः। तदा तां स चतुष्टाव सन्त्रस्तकश्यपाज्ञयः। ततश्चकार सिद्धान्तं निर्मलं ब्रह्मभञ्जनं। व्यासः पुराणसूत्रं च पप्रच्छ वाल्मीकिं यदा। मौनीभूतश्च सस्मार तामेव जगदम्बिकां। तदा चकार सिद्धान्तं तद्धरेण मुनीश्वरः। सम्प्राप्य निर्मलं ज्ञानं ब्रह्माण्डध्वंसदीपकम्। पुराणसूत्रं श्रुत्वा च व्यासः कृष्णकलोद्भवः। तां शिवां वेददध्यौ च शतवर्षं च पुष्करे। तदा त्वत्तो वरं प्राप्य सत्कवीन्द्रो बभूवः। तदा वेदविभागं च पुराणं च चकार सः। यदा महेन्द्रः पप्रच्छ तत्त्वज्ञानं सदाशिवं। क्षणं तामेव सञ्चित्य तस्मै ज्ञानं ददौ विभुः। पप्रच्छ शब्दशास्त्रं च महेन्द्रश्च बृहस्पतिं। दिव्यं वर्षसहस्रं च सात्वां दध्यौ च पुष्करे। तदा त्वत्तो वरं प्राप्य दिव्यवर्षं सहस्रकम्। उवाच शब्दशास्त्रं च तदर्थं च सुरेश्वरम्। अध्यापीताश्च ये शिष्याः तैरधीतं मुनीश्वरैः। ते च तां परिसञ्चित्य प्रवर्तते सुरेश्वरीम्। त्वं संस्तुता पूजिता च मुनीन्द्रैः मनुमानवैः। दैत्येन्द्रैश्च सुरैश्चापि ब्रह्मविष्णुशिवादिभिः। जडीभूतः सहस्रास्य पञ्चवक्त्र चतुर्मुखः। यां स्तोतुं किमहं स्तौमि तामेकास्येन मानवः। इति उक्त्वा याज्ञवल्क्यश्च भक्तिनम्रात्मकन्धरः। प्रणनाम निराहारो रुरोद च मुहुर्मुहुर्। ज्योतिरूपा महामाया
तेन दृष्ट्वापि उवाच तं सुकवीन्द्रो भवेतुक्त्वा वैकुण्ठं च जगामहे याज्ञवल्क्यकृतं वाणी स्तोत्रम् एतत्तु यः पठेत् स कवीन्द्रो महावाग्मी बृहस्पतिसमो भवेत् महामूर्खस्य दुर्बुद्धिः वर्षम् एकं यदा पठेत् स पण्डितश्च मेधावी सुकवीन्द्रो भवेत् ध्रुवम् इति श्री याज्ञवल्क्य विरचितं बुद्धिस्तोत्रं सम्पूर्णम्।